तुरितदिमिरचन्द्रो दुष्टकन्द्र सुरकुवलय चन्द्र सूर्यवंशाब्दिचन्द्रा स्वजननिवगचन्द्रश्छत्रुराजीवचन्द्र प्रणत कुमुत चन्द्र पादुमां रामचन्द्रा कल्याण तं कौशिक कलानिदे काञ्चनशैलतीरं कञ्चादनेत्रं करुणासमुद्रं कागोस्तरामं कलयामि चेत्ते राजीवाय तलोचनं रघुवरं नीलोद्बलश्यामलं मन्ताराञ्चितमण्डपे सुललिते सौवर्णगे पुष्पगे आस्थाने नवरत्नराजिखिते सिंहासने संस्थितम् सीतालक्ष्मणलोकबालसहिदं वन्ते मुकेन्द्रास्पदम् ध्याये रामं सुदांसुं नद सकलभवारण्यधाभप्रहारम् श्यामं शान्तं सूरेन्द्रं सुरमुनिविनुतं कोडिसूर्यप्रकाशम् सिदा सौमित्रे सेव्यं सुरनर सुगमं दिव्यसिंहानस्तं साग्ने रामचन्द्रं स्मितरुषिर मुगं सर्वथा मे प्रचिन्नम् चक्रुन् मुनि वन्तनियमचक्रुन्मुनि वृन्तै लम्बमानदुलसे वनमालं चिन्तयामि सततं रघुवीरम् सम्पूर्णचन्द्रवदनं सरसि रुहाक्षम् माणिक्यकुण्डलधरं मुकुटाभिरामम् साम्बेय गौरवसनं सरसामहस्तम् श्रीरामचन्द्रमणिसं मनसा स्मरामि मातु पार्श्वे चरन्तं मणिमयसयने मञ्जुभूषाञ्जिदाङ्गं मन्तं मन्तं बिबन्तं मुगुलिनतनयनं संयमन्यस्नानक्रम् अङ्गुळ्यक्रै स्पृजन्तं सुग परवशय सस्मितालिङ्गिदाङ्गम् गाढं गाढं जनन्य कलयतु हृदयं मामघं रामपालम् रामाभिरामम् नयनाभिरामं वाचाभिरामं वदनाभिरामं सर्वाभिरामं ससदाभिरामं वन्ते सदा दासरथीं चररामम् रासत्वब्दोचारमात्रेण मुहानिर्यादिपादक पुनः प्रवेशविद्यास मकारस्तो कवाडव अनर्गमाणिक्यभिराजमान श्रीपादकालङ्कृद शोभनाभ्याम् अशेष बृन्तारगवन्दिताभ्यां नमो नम रामपदाम्बुजाप्यां राम सलत् गणककुण्डलोलसिददिव्यगण्डस्थलम् चरचार जगन्मयं चरणपद्मगङ्गाश्रयं चतुर्विध बलप्रदं चिदं समखिलास्पदं दशरथात्मजं चिन्तये सनन्तनमुनिप्रियं सकलवर्णवेदात्मजम् समस्तनि मागमस्फुरित तत्पसिंहासनम् सहस्रणयनाब्ज चात्यमरभृन्दसेवितम् समष्टिपुरवल्लभवं दशरथात्मजं चिन्तये जाग्रुशोक्तिकालविलसत्त्वात्मा चिन्मात्रगम् चैतन्यात्मघमादिपापरिहृदं भूम्यादिधन्मात्रगम् साम्भव्यादिसमस्तयोगकुलगं सांख्यादि तत्वात् परम् संतावाच्यमघं नमामि सततं व्युत्पत्तिनास्त परम् इक्ष्वागुवंशार्णवचातरत्नम् शेताङ्कना यौवनभाग्यरत्नं वैगुण्डरत्नं मम भाग्यरत्नम् श्रीरामरत्नं शिरसा नमामि इक्ष्वागुनन्दनं सुग्रीवगोचितम् त्रैलोक्यरक्षकं सत्यसन्तं सदा राघवं रघुपतिं राजेवलोचनं रामचन्द्रं भजे राघवेशं भजे भक्तप्रियं भक्तसमाधिगं गं चिन्तागरं चिन्तितकामधेनुम् ेन्द्र कोडित्युदिभास्वरं तम् रामं भजे राघवरामचन्द्रम् श्रीरामम् जनकक्षिधीश्वरसुधा वक्त्रां भुजाहारिणम् श्रीमद्भानुकुलाब्धिकौस्तुभमणिं श्रीरत्नवक्षस्थलम् श्रीघण्डात्यमरोगरत्नमकुटालङ्कारपादाम्बुजम् श्रीवत्सोज्वलमिन्त्रणिलचत्रुशं श्रीरामचन्द्रं श्री भजे रामचन्द्र सरिताकथामृतं लक्ष्मणाग्रजगुणानुकीर्तनम् व पादसेवनम् सम्भवन्तु मम जन्म जन्मनि अज्ञानसम्भव भवाम्बुधिभाग्ने रव्यक्ततत्त्वनि करप्रणवातिरूढाः सीतासमेतमनुजेन कृदन्तराळे णप्रयाणसमये मम सन्नितते रामो मत्कुलदैवतं सगरुणं रामं भजे सादरम् रामेण किल कोराभावणि रामाय तस्मै नमः रामान्नास्ति जगत्रये कसुलभो रामास्य दासों जघम् रामे प्रीतिर देव मे कुल कुरो श्रीराम रक्षव मां वैदेहि सगिदं सुरतृमदले हैमे महामण्डवे मध्येष्पगमासने मणिमये वीरासने संस्थितम् अग्रे वाचयति प्रवञ्चन्नः सुते तत्त्वं मुनिप्यपरम् व्याख्यान्तं परताभिः परिवृतं रामं भजे श्यामलं। वामे भूमिसुता पुरस्तु घनुमान् पश्चात् सुमित्रा दुश शत्रुघ्नो भरदस्य पार्श्वदलयोर्वाय्वादिकोणेष्वी सुग्रीवः स विभीषस्य युवराट् सुदो जाम्भवान् मध्ये नीलसरोज कोमरुषिं रामं भजे श्यामळम् के गुराङ्कदगङ्गैर्मणिगणैर्वैरोचमानं सदा रागाभर्वणि चन्द्रकोडे चत्रुसं चत्रेण वैराजितम् सयुते मध्ये महामण्डपे देवे संपरतादिभिः परिवृतं रामं भजे श्यामलं। साकेते शरदिन्दुगुन्तधबले सौके मगामण्डभे पर्यस्तागरुता पडले कर्पूरति भोज्वले सुक्रि वाङ्कद वायुपुत्र सेवितं। सौमित्रिणा से लीलामानुष विग्रगं रघुपदी रामं भजे श्यामळम् सान्तं शारद चन्द्रकोडि चत्रुषं चन्द्राभि रामाननम् चन्द्रार्काग्निकासि कुण्डलदरम् चन्द्रावं सस्तुतं पुस्तक विलसत् पुस्तकसाक्ष्यशूद्रविलसद् व्याख्यानमुत्राकरम् देवे सम्परातिभिः परिवृतं रामं भजे श्यामलं।